श्री स्तोत्र अष्टकस्तोत्र गणेशाय नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकदाहस्ते महालक्ष्मी नमस्तुते। ते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपाप हरे महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःख हरे महालक्ष्मी नमोस्तुते ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमस्तु ते आद्यरिते देवी शक्ति महेश्वरी योग जय महालक्ष्मी नमोस्तुते स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तुते पद्मासन स्थिते देवी पर स्वरूपिणी परमेशी जगन्मातर महालक्ष्मी नमोस्तुते धरे देवी, नाना अलंकार भूषिते जगत्स्थि जगन्मात महालक्ष्मी नमस्तुते महालक्ष्मक स्त्रोत्र य पठे भक्तिमा नर सर्विद्धिमोति राज्य प्राप्न सर्वदालेटे नि महापाप विनाशन दिखकाल य पठे निम धनधान्य सामताल पठे नि महाशत्रु विनाशन महालक्ष्मीर्भव नि दाशुभा नमस्ते स्तु महामा श्रीपीठे सुरपूजि शंखचक्र गदा हस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपाप हरे देवी महालक्ष्मी नमोस्तुते ते सर्वज्ञे सर्ववरदे भयंकरी सर्वदुःख हरे महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते महेश्वरी आद्यशक्तिमहेश्वरी योग योगजययोगसम्भुते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मात महालक्ष्मी नमोस्तुते श्वेतांबर धरे देवी नाना अलंकार भूषिते जगत्स्थिते जगन्मात महालक्ष्मी नमोस्तुते महालक्ष्म्यष्टकं स्तोत्रं य पठेत् भक्तिमान् नरः सर्वसिद्धिं वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापाप विनाशनं द्विकालं यः पठे नित्यं धनधान्य त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदाशुभाव नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकदाहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपाप हरे महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्ट भयङ्करि सर्वदुःख महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमस्तु ते आद्य अंतरहिते देवी अध्यक्षती महेश्वरी योग जय योग संबुदे महालक्ष्मी नमोस्तुते स्थूलसूक्ष्ममहारौद्रे महापाप महा हरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशे जगन्मातल महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोस्तु ते महालक्षक स्त्रोत्र पठे भक्तिमा नर सर्विद्धिवापनोति राज्य प्राने सर्वदालेे नि महापाप विनाशन दिखकाल य पठे निम धनधान्यसमतालम य पठे नि महाशत्रु विनाशन महालक्ष्मीर्भव नि प्रसन्ना वरदा शुभा नमस्ते स्टू महामा श्रीपीठे गदा हस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे भयंकरी, सर्वपाप हरे देवि महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्ट भयङ्करि सर्वदुःख हरे देवि महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते महेश्वरी योगजय योगजययोगशम्भुते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशी जगन्मात महालक्ष्मी नमोस्तुते धरे देवी भूषिते जगत्स्थि जगन्मात महालक्ष्मी नमस्तुते महालक्ष्मक स्त्रोत्र पठे नरः नर सर्विद्धिवानोति राज्यं प्राप्नोति सर्वदा पठे नित्यं महापाप विनाशन द्विकालं य पठे धनधान्य धनधान्यसम त्रिकालं य पठे नि महाशत्रु विनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदाशुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकदाहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपाप हरे महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःख हरे महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमस्तु ते आद्य अंतरहिते देवी आद्यशक्ति महेश्वरी योग जय योग संबुते महालक्ष्मी नमोस्तुते स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तुते पदमासन स्थिति देवी परब्रह्मस्वरूपिणी परमेश जगन्मात महालक्ष्मी नमोस्तुते श्वेतांबर धरे दी नानालंकार भूषिते जगत्स्थिते जगन्मात महालक्ष्मी नमस्तुते महालक्ष्मक स्त्रोत्र य पठे भक्तिमा नर्विद्धिवापनोति राज्य प्राप्ति सर्वदा एक महापाप विनाशन दिखाल पटे निधन धान्यसमताल पठे नि महाशत्रु विनाशन महालक्ष्मीर्भव निम प्रसन्न रदाशुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र हस्ते। महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपाप हरे देवी। महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे भयंकरी। सर्वदुःख हरे देवि महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि आद्यशक्तिमहेश्वरी योगजययोगसम्भुते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महापाप हरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्तिते देवी परब्रह्मस्वरूपिणि परमेश जगन्मात महालक्ष्मी धरे देवी नाना अलंकार भूषिते जगत्स्ते जगन्मात महालक्ष्मी नमोस्तुते महालक्ष्मक स्त्रोत्र य पठे भक्तिमा नर सर्विद्धिमोति राज्य प्राप्ति सर्वदाले पठे नि महापाप विनाशन दिखकाल य पठे निम धनधान्य सामताल पठे नि महाशत्रु महालक्ष्मीर्भवे महालक्ष्मीर्भव नितम

महालक्ष्मी नमोस्तुते ते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपाप हरे महालक्ष्मी महा नमोस्तुते ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःख हरे देवि महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते महेश्वरी आद्यशक्तिमहेश्वरी योग योगजययोगसम्भुते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महापाप हरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेश जगन्मात महालक्ष्मी नमोस्तुते श्वेतांबरा धरे दी नालकार जगत्स्थिते जगन्मात महालक्ष्मी नमस्तुते महालक्ष्मक स्त्रोत्र य पठे भक्तिमा नर सर्विद्धिवापनोति राज्य प्राप्ति सर्वदालेम महापाप विनाशन दिखाल पटे निधन धान्यसमताल पठे नि महाशत्रु विनाशन महालक्ष्मीर्भव नि प्रसन्न वरदाशु भा नमस्ते स्तु महामा श्रीपीठे सुरपूजि शंखचक्र कदा हस्ते महालक्ष्मी नमस्तु नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपाप हरे महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्ट भयङ्करि सर्वदुःख महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवी, दे, देवी। सि दे दे -दे दे भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमस्तु ते आद्य अंतरहिते देवी आद्यशक्ति महेश्वरी योग जय योगुते महालक्ष्मी नमोस्तुते स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तुते पदमासन स्थिति देवी परब्रह्मस्वरूपिणी परमेशे जगन्मात महालक्ष्मी श्वेताम्बर ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्स्थिते जगन्मात महालक्ष्मी नमस्तु ते महालक्षक स्त्रोत्र य पठे भक्तिमा नर सर्विद्धिवापनोति राज्य प्राने सर्वदालेे नि महापाप विनाशन दिखकाल य पठे निम धनधान्यसमतालम य पठे नि महाशत्रु विनाशन महालक्ष्मीर्भव नि प्रसन्ना वरदा शुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते कदाहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजय योगजययोगसम्भुते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महापाप महा हरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणि परमेशि जगन्मातर महालक्ष्मी नमोस्तु ते श्वेतांबर धरे देवी नानालंकार भूषिते जगत्स्थिते जगन्मात महालक्ष्मी नमोस्तुते महालक्ष्म्यष्टकं स्तोत्रं य पठेत् भक्तिमान् नरः सर्वसिद्धिम् वाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापाप विनाशनं द्विकालं य पठे नित्यं धनधान्य समन्विता त्रिकालं य पठे नित्यं महाशत्रु विनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदाशुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकदाहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपाप हरे महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःख हरे महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमस्तु, सर्वा नमस्तु ते आद्य अंतरहिते देवी आद्यशक्ति महेश्वरी योग जय योगुते महालक्ष्मी नमोस्तुते स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तुते पदमासन स्थिति देवी परब्रह्मस्वरूपिणी परमेशे जगन्मात महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्स्थिते जगन्मात महालक्ष्मी नमोस्तु ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेद्भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यम प्राप्त सर्वदा एक काले पठे महापाप विनाशनम द्विकालम य पठे निम्यम धनधान्य सामतालम पठे महा विनाशनम महाशत्रुविनाशन भवे नित्यम प्रसन्ना वरदाशु भा नमस्ते स्तु महामाये श्रीपीठे सुरपूजि शङ्खचक्र कदाहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपाप हरे देवि महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःख हरे देवि महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि आद्यशक्तिमहेश्वरी योगजययोगसम्भुते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महापाप हरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्तिते देवी परब्रह्मस्वरूपिणि परमेशी जगन्मात महालक्ष्मी नमोस्तुते श्वेतांबर धरे देवी नाना अलंकार भूषिते जगत्स्थिते जगन्मात महालक्ष्मी नमोस्तुते महालक्ष्मीष्टक स्त्रोत्र य पठे भक्तिमानरः सर्वसिद्धिम् वाप्नोति राज्यम् प्राप्नोति सर्वदा एककाले पठे नित्यम् महापाप विनाशनम् द्विकालम् यः पठे नित्यम् धनधान्य समन्विता त्रिकालम् यः ्यं महाशत्रु विनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना शुभा